श्रीवराहिदेवी स्तुति ध्यानं कृष्णवर्णां तु वाराहि महिषस्ता महोदरीं वरदां दण्डिनीं खड्गं बिभ्रतीं दक्षिणे करे खेटपात्रा भयाना वामे सुकरास्यं भजाम्यहं नमोस्तु देवी वाराहि जयैकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवतः प्रिये जयक्रोडास्तु वाराहि देवि त्वां च नमाम्यहं जयवाराहि विश्वेसि मुक्ष्यवाराहि ते नमः मुक्ष्यवाराहि वन्दे त्वाम् अन्धे अन्धिनि ते नमः सर्वदुष्टप्रदुष्ठानां वाक्स्तम्भनकरी नमः नमः स्तम्भिनि स्तम्भे त्वं जृम्भे जृम्बिणि ते नमः रन्धे रन्धिनि वन्दे त्वां नमो देवी तु मोहिनी सुभक्तानां किं सर्वेषां सर्वकामप्रदे नमः बाह्यस्तम्भनकरी वन्दे चिस्तम्भिनि ते नमः चक्षुस्तम्भिनी त्वां मुख्यस्तम्भि ते नमो नमः जगस्तम्भिनि वन्दे त्वं जिह्वास्तम्भनकारिणि स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुणाशनम् शीघ्रं वस्यञ्च कुरिते योग्ने वाचात्मके नमः चतुष्टयरूपे त्वां शरणं सर्वदा भजे होमात्मके फट्रूपेण देयध्यानके शिवे देहि मे सकलान् कामान् वाराहि जगदीश्वरी नमस्तुभ्यं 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 नमस्तु नमोन्नमः अनुग्रहस्तुतिः किं दुष्करं त्वयि मनोविश्यं गतायाम् किं दुर्लभं त्वयि विधानवदार्चितायां किं दुष्करं त्वयि प्रकृतिस्मृतिमागतायां किं दुर्जयं त्वयि कृतिस्तुतिवादपुंसाम्